भक्तामरप्रणतमौलिमणिप्रभाणा मोद्योतकन्दलितपापतमो विधानम् सम्यक् प्रणम्य चिन्पादयुगं युगादा वालम्बनं भवजले पतताञ्जनानाम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम् वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरुप्रतिमो विबोध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुंस्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रम् नाभेति किन्निज शिशोः परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासधाम तद्भक्तिरेव मुखरी कुरुते बलान्मा यत्कोकिलः किल मधौ मधुरं विरोति तच्चाम्रचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणाक्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषु माशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दुः आस्तान्तवस्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाण्डे नात्यद्भुतं भुवनभूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र दोषमुपयाति जनस्य चक्षुः पीत्वापयः शशिकरद्युतिदुग्धसिन्धोः क्षारञ्जलञ्जलनिधेरसितुं कैचे यैषान्तरागरुचिभिः परमाणुभिस्त्वम् निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्रणवः पृथिव्याम् यत्ते समानमपरं न हि रूपमस्ति वक्त्रं पते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकम् कस्तान्निवारयति सञ्चरतो यथेष्टम् चित्रं किमत्र यदि ते विदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम् कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुताञ्चलिताचलाना दीपोपरस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोधरोदर निरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदाणाम् विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्खबिम्बम् किं शर्वरीषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमः सुनाथ निष्पन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरे जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु तेजोस्फुरन् मणिषु याति यथा महत्त्वम् नैवं तु काच शकले किरणाकुलेऽपि
मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेऽपि तीनां शतानि शतशो जनयन्ति पुत्रान् नान्यासु तन्त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिं प्राच्येव दिक्जनयति स्फुरदंशुजालम् त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलन्तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युम् नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था त्वामप्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्जितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ति भुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्ति जगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात्तविविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैरशोकतरुसंश्रितमुन्मयोऽथ मा भाति रूपममलं भवतो नितान्तम् स्पष्टोल्लसत्किरणमस्ततमो वितानम् बिम्बन् रवेरिव पयोधर पार्श्ववर्ति सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनिकावदातम् बिम्बं वियद्विलसदंशुलता वितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मिः कुन्दावदात चलचामरचारुशोभम् विभ्राजते तव वपुः कलथौतिकान्तम् उद्यच्छ शङ्खशुचिनिर्झरवारिहार मुच्चैस्तटन् सुरगिरेरिव शातकौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रि परमेश्वरत्वम् गम्भीरतारगवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जय घोषण घोषकः सन् हेतुन्दुभिर्ध्वनति ते यशसः प्रवादि मन्दारसुन्दर नमेरु सुपारिजात सन्तानकादिकुसुमोत्तरवेष्टिरोत्था गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिवः पतति ते वचसान्ततिर्वा शुम्भप्रभा वलय भूरि विभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमा क्षिपन्ति प्रोत्यत्तिवाकर निरन्तर भूरि सङ्ख्या दीप्त्या जयत्यपि निशामपि सोम सौम्या स्वर्गापवर्गगममार्गविमार्गणेष्टः सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणै प्रयोज्यः उन्निद्रहेम नवपङ्कजपुञ्जकान्ते पर्युल्लसन्नखमयूखशिखाभिरामो पादौ पदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशन विधो न तथा परस्य यादृक्प्रभा दिनकृतः प्रहतान्धिकारा तादृक्कुतो ग्रहगणस्य विकासिनोऽपि चोतन्मदाविलविलोलकपोलमूल मत्तभ्रमत्भ्रमरनादविवृद्धिकोपम् ऐरावताभमिभमुत्थतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम् भिन्नेभ कुम्भगलदुज्ज्वलशोणितात् मुक्ताफलप्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामतिक्रमयुगाचलसंश्रितन्ते कल्पान्तकालपवनोत्थतवह्निकल्पम् दावानलं ज्वलितमोज्ज्वलमोऽस्फुलिङ्गम्
विश्वञ्जिघत्सुमिव सम्मुखमापतन्तम् त्वन्नामकीर्तनजलम् शमयत्यशेषम् रक्तीक्षणम् समदकोकिलकण्ठनीलम् क्रोधोद्धतम् फणिनमुत्फणमापतन्तम् आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नामनागदमनीरति यस्य पुंसः वल्गत्तुरङ्गगजगर्जित भीमनाद माजौवलम् बलवतामपि भूपतीना उद्यक्तिवा कर्मयोगशिखापवेतम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोधभीमे युद्धे जयम् विजितदुर्जय जेयपक्षास्त्वत्पादपङ्कजवनाश्रयिणो लभन्ते अम्भोनिधोक्षुभितभीषणनक्रचक्र पाठीनपीठभयदोर्बलवाडवाग्नो रङ्गत्तरङ्गशिखरस्थितयानपात्रास्त्रासं विहाय भवतः स्मरणाद् व्रजन्ते उद्भूतभीषणजलोदरभारभूताः शोच्यान्दशामुपगताश्च्युतजीविताशाः त्वत्पादपङ्कजरजोऽमृतदीर्घदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः आपादकण्ठमुरुशङ्खलवेष्टिताङ्गा गाढम् बृहन्निकटकोटिनिकृष्टजङ्घा तन्नाम मन्त्रमनिशम् मनुजाः स्मरन्तः सद्यः स्वयम् विगतबन्धभया भवन्ति मत्तत्विपेन्द्रमृगराजदवानलाही सङ्ग्रामवारिधिमहोदरबन्धनोत्थम् तस्याशुनाशमुपयाति भयम् भियेव यस्तावकंस्तवमिमम् मतिमानधीते स्तोत्रस्रजन्तव जिनेन्द्रगुणैर्निबद्धाम् भक्त्या मया विविधवर्णविचित्रपुष्पा धत्ते जनोय इह कण्ठगता मजस्रम् तम् मानतुङ्गमवशासमुपैति लक्ष्मीः तम् मानतुङ्गमवशासम्